रामस्य पुत्रः लवः। रामस्य पुत्रः लवः। शिवस्य पुत्रः गणेशः। शिवस्य पुत्रः गणेशः। दशरथस्य पुत्रः रामः। दशरथः पुत्रः रामः। दशरथस्य पुत्रः रामः। दशरथस्य पुत्रः रामः। वसुदेवस्य पुत्रः कृष्णः। वसुदेवस्य पुत्रः कृष्णः। पाण्डुराजस्य पुत्रः अर्जुनः। पाण्डुराजस्य पुत्रः अर्जुनः। रावणस्य पुत्रः मेघनादः। रावणस्य पुत्रः मेघनादः। रामस्य पुत्रः लवः। शिवस्य पुत्रः गणेशः। दशरथस्य पुत्रः रामः। वसुदेवस्य पुत्रः कृष्णः। पाण्डुराजस्य पुत्रः अर्जुनः। रावणस्य पुत्रः मेघनादः। लवस्य पिता रामः। लवस्य पिता रामः। गणेशस्य पिता शिवः। रामस्य पिता दशरथः। कृष्णस्य पिता वसुदेवः। अर्जुनस्य पिता पाण्डुराजः। मेघनादस्य पिता रावणः। उत्तमम्।